यत्रैवरङ्गपदिना बहुमानपूर्वं नित्रालुना अभिनियतं निहिता कडक्षा प्रायेण देवी भव दिव्यपते कोदावरी जगदितं पयसा पुनीते यस्यां समेत्य समयेषु सिरं निवासात् भागीरदि अधिप्रहृदयोभिभवन्ति पुण्यागा नाकेशयसुदनुभक्षिरदगतं ते जातस्वयं वरपदि पुरुषपुराणगा एवं विता समुचितं प्रणयं भवत्या सन्दर्शयन्ति परिहासकिरसखीनां त्वद्भुक्तमाल्यसुरभिकृतचारुमूलेः हि भुजान्धरगतामपि वै जयन्तीं पत्युस्तवेश्वरिमितप्रतिकात लोलागा वर्हातभत्र रुचिमा रचयन्ति भृङ्गाग आ मोदवत्यभि अपि रागान्विदा अभी, अभि गुणोत्तर अभि मौलिस्रजा तव मुकुन्द किरीटपाजा को देवदरिदा कल्वै जयन्ती त्वन्मौलिदा मणिविभो शिरसा गृहीते स्वच्छन्दकल्पितसपीदि रसप्रमोदाः मञ्जुस्वना मधुलिहो विदतुस्वयं ते स्वायं वरं कमपि मङ्गलदूद्यघोषम् अडिएन रामानुज दासन अडिएन रामानुज दासन इप्पनम् में गोदास्तुति सेविक्लाम विश्वायमानर जैसा कमले ननाबौ बक्षस्तले च कमलास्थन चन्दनेन आमोदितो अपि निकमैर्विपुरङ्क्रियुक्ते तत्ते न तेन शिरसा तव मौलिमालां सुढापतेन परिगृह्य तवोत्तरीयम् मालामभित्वदलकैरदिवास्य दत्तां प्रायेण रङ्गपदिरेश पिबत्ति गोते महाधिकारं तुङ्गैरकृत् त्रिमहिरस्वयमुत्तमाङ्गैः यं सर्वगन्धै दिशादरमुद्वहन्ति आमोदमन्यमधिगच्छति मालिकाभिः सो अभिद्वतीय कुटिलालकवासिदभिः धन्ये समस्तजगताम् वितुरुत्तमाङ्गे त्वन्मूलिमाल्यर आ... माल्यपरसंबरे न भूयघा हिन्दी वरस्रजमिबाध तद्वतीया ज्ञाकेकराणि बहुमान बहुमान् विलोकिदानि रङ्गेश्वरस्य तव च प्रणयानुबन्धात् अन्योन्यमाल्य परिवृद्धिमविष्टुबन्धः पाचालयन्ति वसुदे रसिगास्त्रिलोकीं न्यूनाधिगत्वसमदाविशयैर्विबाधैः दूर्वादळप्रतिमया दवदेह गान्ध्या को रोचना रुचिरया सरुजेन्दिराया आसीतनुजितसिका वळकण्डशोभं माङ्गल्यतं प्रणमतां मधुवैरि गात्रम् अडियन् रामानुजदासन्